अङ्गम् हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव पुलाभरणम् तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधती वदने मुरारे प्रेमत्रपप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेय सामे श्रियं दिशतु सागरसम्भवाया मेलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवे मम बाह्वन्तरेमभुजितश्रितकौसुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाना कल्याणमावहतु मे कमलालया कालाम् मुदालि ललितो रसिकैतभा धाराधरे स्फुरति यातणि दङ्गनेव मातुः समस्तजताम् महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत् तदिहमर्थरमीक्षणार्थम् मङ्गालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् रविद्विषोऽपि एषम् निषीदतोक्षणमीक्षणार्थम् in